ഓം ശ്രീ ഗണേശാ നമ ശ്രീ ഗണേശ പഞ്ചരത്നം മുദാത്ത മോദകം സദാ വിമുക്തിസകം കളാധരാവസകം വിളസി ലോകരക്ഷക ൈകം വിനശിതേ പദൈത്യകം നാശുഭാശുനശകം നമു വിനായം നേതരാതിമീകരം നോദിതർക്കാസ്വരം നമസ്തുരജരം നാരികുദ്ധരം सुरेश्वरम् निधीश्वरम् गजेश्वरम् गणेश्वरम् महेश्वरम् तमाश्रये परात्परम् निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोदरं वरं वरे भवत्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तरायकृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् गणेशपञ्चरत्न मादरेण योऽन्वहम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषताम् सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात् इति श्रीमशङ्कराचार्यकृत कृत श्रीगणेश पञ्चरत्नम् सम्पूर्णम् ॐ श्री विनायकाय नमः ॐ श्री गणेशाय नमः स्वस्ति